क्षीणहते कुमारे मनः समाधाय तदेन्द्रकल्पं समाधितेशेन्द्रजितं सरोषात् प्रवस्त्रवृक्षसकलगणां वरिष्ठः सुरासुराणामपि शोकदाता सुरेषु सेन्द्रेषु दुष्टकर्मा पितामहाराजनसञ्चितास्त्रः तवास्त्रबलमासाद्यनासुरानमरुद्गणाः सेवसवरे स्थातुं सुरेश्वरसमाश्रिताः न कश्चित् पुरुलोकेषु संयुगे नगदः समः बुधवीर्याभिमुक्तश्च तपसाभिरक्षितः देशकालविभाजज्ञः त्वमेव सत्तमः न तेऽस्ति शक्यं सबलेषु कर्मणा न तेऽस्ति कार्यम् अतिपूर्वमन्त्रणे न सोऽस्ति कश्चित् त्रिषुसङ्ग्रहेषु वै न वेदयस्तेऽस्तबलं बलं ममानुभवं तपसो बलं च ते पराक्रमश्चास्त्रबलं च संयुगे न त्वं समासाद्य रणममध्ये मनश्रवं गच्छति निश्चितार्थम् निहता किङ्कराः सर्वे जम्बुमाले च राक्षसः अमात्यपुत्रा वीराश्च पञ्च क्षीराग्रयागिनः बलानि सुसमृद्धानि शाश्वतानि च सहोदरस्ते ललितः कुमारो तथस्तसूदितः न हि तेष्वेव वेसारो यस्त्वय्येष्वनिषद्घना इदं निदृष्ट्वा मतिमन्महद्बलं कवेर्प्रभावं च पराक्रमं च त्वमात्मनश्चाभिसरीक्ष्यसारं कुरुष्व वेगं स्वबलानुरूपं बलावमर्दस्मै सन्निकृष्टे यथा गजेषां नदिशां च शत्रौ तथा समीक्ष्यात्मबलं परं च समारभस्त्वास्त्रविदां वरिष्ठ न वीरसेना न सोच्यवन्ति न वज्रमादाय विशालसारं न मारुतस्यास्य गतिप्रमाणं न चाप्यकल्पः करणेन हन्तुम् तमेव मर्थं प्रथमीक्ष्य सम्यक् स्वकर्मसाम्याद्यसमाहितात्मा स्वरं सुदिव्यं धनुषोऽस्त्रवीर्यं प्रदातुं कर्मसमारभस्व न कल्पिनुमतिश्रेष्ठा यस्त्वां सम्प्रेषयाम्यहम् इयं चराधर्माणां क्षत्रस्य समकर्मता नानाशस्त्रैश्च सङ्ग्रामे वैशालद्यवलिन्दम अवश्यमेव बोद्धव्यं काम्यश्च विजयोर्णे ततः पितुस्तद्वदमनससम्यक् रक्तसुरप्रभावः चकारभक्तो महीनसत्त्वो रणवीरप्रतिपन्नबुद्धिः ततैस्तैः स्वगणैरिष्टैः इन्द्रजित्प्रतिरोदितः युद्धोद्रक्तोत्साहः सङ्ग्रामं प्रत्यपद्यत श्रीमान् पद्मपलासाक्षो राक्षसाधिपतये सुरः निर्जगामः तेजः समुद्रकिव पर्वसु सपक्षिराजा निरतुल्यवेगी